श्री सुदर्शन अष्टोत्तरशतनामावळि। ॐ सुदर्शनाय नमः। ॐ चक्रराजाय नमः। ॐ तेजोव्यूहाय नमः। ॐ महाद्युतये नमः। ॐ सहस्रबाहुवे नमः। ॐ दीप्ताङ्गाय नमः। ॐ अरुणाक्षाय नमः। ॐ प्रतापवते नमः। ॐ अनेकादित्यसङ्काशाय नमः। ॐ ध्वजालाभिरञ्जिताय नमः। ॐ सौधामिनी सहस्राभाय नमः। ॐ मणिकुण्डलशोभिताय नमः। ॐ पञ्चभूतमनोरूपाय नमः। ॐ षट्कोणान्तरसंस्थिताय नमः। ॐ अरान्तःकरणभूताय नमः। ॐ रोषभीषणविग्रहाय नमः। ॐ हरिपाणिलसत्पद्माय नमः। ॐ विहारराममनोहराय नमः। ॐ श्रीकाररूपाय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वलोकार्पितप्रभवे नमः। ॐ चतुर्वेषसहस्राराय नमः। ॐ चतुर्वेदमयाय नमः। ॐ अनलाय नमः। ॐ भक्तचान्द्रमसज्योतिषे नमः। ॐ भवरोगविनाशकाय नमः। ॐ मकारात्मने नमः। ॐ रक्षोत्कृषिताङ्गाय नमः। ॐ सर्वदैत्यग्रेवणाळ नमः। ॐ विभेदनमहागजाय नमः। ॐ भीमदंष्ट्राय नमः। ॐ ज्वालाकाराय नमः। ॐ भीमकर्मणे नमः। ॐ त्रिलोचनाय नमः। ॐ नीलवर्णाय नमः। ॐ नित्यसुखाय नमः। ॐ निर्मलश्रियै नमः। ॐ निरञ्जनाय नमः। ॐ रक्तमाल्याम्बरधराय नमः। ॐ रक्तचन्दनरूषिताय नमः। ॐ रजोगुणाङ्घ्रये नमः। ॐ शूराय नमः। ॐ रक्षकुलयमोपमाय नमः। ॐ नित्यक्षेमकराय नमः। ॐ सर्वज्ञाय नमः। ॐ पाषण्डजनमण्डनाय नमः। ॐ नारायणाज्ञानानुवर्तिने नमः। ॐ लनमार्तप्रकाशकाय नमः। ॐ फणिनन्दनदोर्दण्डखण्डनाय नमः। ॐ विजयाकृतये नमः। ॐ मित्रभाविने नमः। ॐ सर्वमयाय नमः। ॐ तमोविध्वंसनाय नमः। ॐ रजःसत्त्वतमोद्वर्तिने नमः। ॐ त्रिगुणात्मने नमः। ॐ त्रिलोकधृते नमः। ॐ हरिमायागुणोपेताय नमः। ॐ अव्ययाय नमः। ॐ अक्षस्वरूपभाजे नमः। ॐ परमात्मने नमः। ॐ परञ्ज्योतिषे नमः। ॐ पञ्चकृत्यपरायणाय नमः। ॐ ज्ञानशक्तिबलैश्वराय नमः। ॐ वीर्यतेजप्रभामयाय नमः। ॐ सत्पराय नमः। ॐ पूर्णाय नमः। ॐ वाङ्मयाय नमः। ॐ वाताय नमः। ॐ अच्युताय नमः। ॐ जीवाय नमः। ॐ हरये नमः। ॐ हंसरूपाय नमः। ॐ पञ्चाशत्पीठरूपाय नमः। ॐ मातृकामण्डलाध्यक्षाय नमः। ॐ मधुध्वंसिने नमः। ॐ मनोमयाय नमः। ॐ बुद्धिरूपाय नमः। ॐ वित्तसाक्षिणे नमः। ॐ साराय नमः। ॐ हंसाक्षरद्वियाय नमः। ॐ मन्त्रयन्त्रप्रभावाय नमः। ॐ विभवे नमः। ॐ क्रियास्पदाय नमः। ॐ शुद्धाय नमः। ॐ त्रिविक्रमाय नमः। ॐ निरायुधाय नमः। ॐ असरम्याय नमः। ॐ सर्वायुधसमन्विताय नमः। ॐकाररूपाय नमः। ॐ पूर्णात्मने नमः। ॐ आङ्कारात् साध्यभञ्जनाय नमः। ॐ ऐङ्काराय नमः। ॐ वाक्प्रदाय नमः। ॐ वाग्मिने नमः। ॐ श्रीङ्कारैश्वर्यवर्धनाय नमः। ॐ क्लीङ्कारमोहनाकाराय नमः। ॐ हूं फट् क्षोभणाकृतये नमः। ॐ इन्द्रार्पितमनोवेगाय नमः। ॐ धरणीभारनाशकाय नमः। ॐ वीराराध्याय नमः। ॐ विश्वरूपाय नमः। ॐ वैष्णवाय नमः। ॐ विष्णुभक्तिदाय नमः। ॐ सत्यव्रताय नमः। ॐ सत्यवराय नमः। ॐ सत्यधर्मानुज्ञकाय नमः। ॐ सुदर्शनाय नमः। ॐ नारायणकृपाव्यूहतेजस्कराय नमः। इति श्री सुदर्शन अष्टोत्तरशतनामावली सम्पूर्णम्।